जय गुरुजी। अथ श्री शिव महापुराणे द्वितीयायां रुद्रसंहितायां प्रथम खंड अथ षष्ठोऽध्यायः। ब्रह्म उवाच भो ब्रह्मन् साधु पृष्टोऽहं त्वया विबुधसत्तम लोकोपकारिणा नित्यं लोकानां हितकाम्यया यच्छ्रुत्वा सर्वलोकानां सर्वपापक्षयो भवेत् तदहं ते प्रवक्ष्यामि शिवतत्त्वमनामयं। शिवतत्त्वं मया नैव विष्णुनापि यथार्थतः ज्ञातश्च परमं रूपम् अद्भुतं च परेण न महाप्रलयकाले च नष्टे स्थावरजङ्गमे आसीत्तमोमयं सर्वं नरकग्रहतारकम् अचन्द्रमनहोरात्रं नित्यनीलभुजलम् अप्रधानं वियच्छून्यं यतेजो विवर्जितम् अदृष्टत्वादिरहितं शब्द स्पर्श समुज्जिज्ञतम् अव्यक्तगन्धरूपं च रसत्यक्तमदिङ्घकम् इत्थं सत्यन्ततमसे सूचिमेघे निरन्तरे तत्सदब्रह्मेति यच्छ्रुत्वा सदेकं प्रतिपद्यते इति दृश्यं यदा नासीत् तत्सदसदात्मकं योगिनो तर्हिताकाशे यत्पश्यन्ति निरन्तरम् अमनो गोचरं वाचां विषयं न कदाचन अनामरूपवर्णं च न च स्थूलं न यत्कृशम् अह्यस्वदीर्घमलधु गुरुत्वपरिवर्जितं न यत्रापचय कश्चित् तथा नोपचयोऽपि च अविद्यते सचकितं यदस्तीति श्रुति पुनः सत्यं ज्ञानमनन्तं च परानन्दं परं महः अप्रमेयमनाधारं विकारमनाकृति निर्गुणं योगिगम्यच्च सर्वव्याप्येककारकं निर्विकल्पं निरारभ्यं निर्मायं निरुपद्रवम् अद्वितीयमनादन्तं विकासं चिदात्मकं यस्येत्थं संविकल्पं संज्ञासंयोक्तितस्मवे कियता चैव कालेन द्वितीयेच्छा भवेत् किल अभूतेन स्वमूर्तिश्च तेनाकल्पी स्वलीलया सर्वैश्वर्यगुणोपेता सर्वज्ञानमयी शुभा सर्वगा सर्वरूपा च सर्वदृक् सर्वकारिणी सर्वैकवन्दा सर्वाद्या सर्वदा सर्वसंस्कृति परिकल्प्येति तां मूर्तिमैश्वरीम् ऐश्वरीं शुद्धरूपिणम् अद्वितीयमनादन्तं सर्वाभासं चिदात्मकम् अन्तर्दधे पराख्यं यद् ब्रह्म सर्वगमव्ययम् अमूर्ते यत्पराख्यं वै तस्य मूर्ति सदाशिव अर्वाचीना पराचीना ईश्वरं तं जगुर्बुधा शक्तिस्तदैकलेनापि स्वैरं विहरता तनु स्वविग्रहात् सर्वयं सृष्टा स्वशरीरानपायिनी प्रधानं प्रकृतिं तां च मायां गुणवतीं परां बुद्धितत्त्वस्य जननी मा उर्विकृतिर्वर्जितां सा शक्तिरम्बिका प्रोक्ता प्रकृतिः सकलेश्वरी त्रिदेव जननी नित्या मूलकारणमित्युत अस्या अष्टौ भुजाश्वा सन् विचित्रवदना शुभा एका चन्द्रसहस्रस्य वदने पाश्च नित्यश नानाभरणसंयुक्ता नानागतिसमन्विता नानायुधधरा देवी फुल्लपङ्कजलोचना
अचिन्त्य तेजसा युक्ता सर्वयोनिसमुद्यता एकाकिनी यदा माया संयोगाच्चाप्यनेकिका परः पुमानीश्वर स शिवशम्भुरनीश्वर शीर्षे मन्दाकिनी धारी बालचन्द्रस्त्रिलोचन पंचवक्त्र प्रसन्नात्मा दशबाहुस्त्रिशूलधृक् कर्पूरगौरसुसीतो भस्मदधूलितविग्रह युगपञ्चतया शक्त्या साकं कालस्वरूपिणा शिवलोकामिदं क्षेत्रं निर्मितं तेन ब्रह्मणा तदेव याशिकेत्येतत् प्रोच्यते क्षेत्रमुत्तमं परं निर्माणसंख्यानं सर्वोपरि विराजितं तभ्यां च रममाणाभ्यां तस्मिन् क्षेत्रे मनोरमे परमानन्दरूपाभ्यां परमानन्दरूपिणं मुने प्रलयकालेऽपि न तत्क्षेत्रं कदाचन विमुक्तं हि शिवाभ्यां यद विमुक्तं ततो विदु अस्यानन्दवनं नाम पुराकारी पिनाकिना क्षेत्रस्यानन्दहेतुत्वा विमुक्तमनन्तरम् अथानन्दवने तस्मिन् शिवयो रममाणयो इच्छेत्यबुत्सुरर्षेः सृज्य कोऽप्यपर किल यस्मिन् यस्य महाभार मावां स्वस्वैरचारिणो निर्वाणधारणं कुर्वन् केवलं काशिशायिनो स एव सर्वकुरुतात् स एव परिपातु च स एव संवृणोत्वन्ते मदनुग्रहतस्तदा चेतस्ममुद्रमाकुञ्च्य चिन्ताकल्लोललोलितं सत्वरत्नं तमोग्राहं रजोविद्रुमवल्लितं यस्य प्रसदातिष्ठाव सुखमानन्दकानने परिक्षिप्तमनोवृत्तो बहिष्कृतातुरे सुखं सम्प्रधार्येति स विमुत्स्या शक्त्या परेश्वर सव्ये व्यापारया चक्रे दशमेङ्गे सुधासवं ततः पुमानावीरासीदेकस्त्रैलोक्यसुन्दर शान्तसत्त्वगुणोद्रिक्तो गाम्भीर्यामितसागर तथा च क्षमया युक्तो मुने लब्धो पमोऽभवत् इन्द्रनीलधुती श्रीमान् पुण्डरीकोत्तमेक्षण सुवर्णकान्तिभृश्रेष्ठ दुकूलयुगलावृत लसत प्रचण्ड दोर्दण्ड युगलोह्यपराजित ततः स पुरुषं शम्भुं प्रणम्य परमेश्वरं नामानि कुरु मे स्वामी वन्दन् कर्म जगादिति तिच्छुत्वा वचनं प्राह शङ्कर संप्रभु पुरुषं तं महेशानो वाचा मे गगमीरया शिव उवाच विष्णवती व्यापकत्वाते नाम ख्यातं भविष्यति बहून्यन्यानि नामानि भक्तसौख्यकराणि तपः कुरु दृढो भूत्वा परमं कार्यसाधनम् इत्युक्त्वा श्वासमार्गेण ददौ च निगमं ततोच्युत शिवं नत्वा चकार विपुलं तप अन्तर्धानं गतः शक्त्या स्वलोकं परमेश्वर दिव्यं 12,000 वर्षतप्त्वापि चाच्युत न प्राप स्वाभिलषितं सर्वदं शम्भुदर्शनं ततः संशयमापन्नं निश्चितं हृदि सादरं मयाध किं प्रकर्तव्य इति विष्णु शिवं स्मरन्
एतस्मिन्नन्तरे वाणी समुत्पन्ना शिवाशुभा तपःपुनः प्रकर्तव्यं संशयस्यापनुतये ततस्तेन च तच्छ्रुत्वा तपस्तप्तं सुदारुणं बहुकालं तदा ब्रह्म ध्यानमार्गपरेण हि ततः स पुरुषो विष्णु प्रबुधो ध्यानमार्गत सुप्रीतो विस्मयं प्राप्य किं यतत्वमहो इति परिश्रमवतस्तस्य विष्णु स्वाङ्गेभ्य एव च जलधारा हि संयाता विधिधारीशवमायया अभिव्याप्तं च सकलं शून्यं यतन्महामुने ब्रह्मरूपं जलं भूतस्पर्शनात्पापनाशनं तदा श्रान्तश्च पुरुषो विष्णुस्तस्मिन् जले स्वयं सुष्वापपरमप्रीतो बहुकालं विमोहितः नारायणेति नामापि तस्यास्य श्रुतिसम्मतं नान्यत्किञ्चित्तदा ह्यासीत् प्राकृतं पुरुषं विना एतस्मिन्नन्तरे काले न्यासन्महात्मनः तत्प्रकारं शृणु प्राज्ञ गदतो मे महामते प्रकृतेश्च महानासीन् महतश्च गुणास्त्रस्य अहङ्कारस्ततो जात स्त्रीविदो गुणभेदत तन्मात्रश्च ततो जाता पञ्चभूतानि वेतत तदैव तानीन्द्रियाणि ज्ञानकर्ममयानि च तत्त्वानामीति संज्ञायेन मुक्तं ते ऋषिसत्तम जडात्मकच्च तत्सर्वं प्रकृते पुरुषं विना तत्तदेकीकृतं तत्त्वं चतुर्विंशतिसंख्यकं शिवेच्छया गृहीत्वा स सुष्वापब्रह्मरूपके इति श्रीशिवमहापुराणे द्वितीयायां रुद्रसंहितायां प्रथमखण्डे षष्ठोपाख्याने विष्णुत्पत्तिवर्णनं नाम षष्ठोऽध्यायः। जय गुरुजी।